व्याख्या मुद्रा करसर सृजय पुस्तक शंखचक्रे बिभ्रद्भिन्न स्फटिक रुचिरे पुंडरीके निषण अम्लान श्री रमृत विषदैरंशभि प्लावयन्माम् आविर्भूयाद् दनग महिमा मानसे वागधीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेश नाशाय गोविंदाय नमो नमः। संस्कृत शौर्य आमकोटले संबद्धा समीप विद्वांस समीप जिज्ञासभा छात्रा सहृदय सज्जना एतस्य संस्कृत शौर्य आमकपटलस्य संस्थापक प्रबंधकश्च डॉक्टर राजकुमार समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः सांप्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथम पादस्य विचारः चलति। तत्र अस्मासे निष्कादिभ्यः इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने एतस्य काशिका ग्रंथस्थस्य व्याख्यानस्य विचारः संजातः। अद्य समा तत्र महाभाष्य दृष्ट्या विचारः भवति। अत्र पूर्वे भाष्यकारः पृच्छति असमासे निष्कादिभ्यः इति सूत्रे असमास इति शब्दस्य ग्रहणस्य का आवश्यकता वर्तते, किमर्थम् असमास इति शब्दः अत्र गृहीतः वर्तते इति विषये अत्र पूर्वं प्रश्नः जायते। यद्यपि सामान्य रूपेण असमासे निष्कादिभ्यः इति सूत्रे अत्र असमासे इति ग्रहणस्य विषये काशिकाकारेण तत्र विचारः विहितः, किन्तु अत्र भाष्यकारः स्वदृष्ट्यापि अत्र विचारं विदधाति। किमर्थमत्र अत्र असमासनिष्कादिभ्यः इति सूत्रे असमास इत्यस्य ग्रहणं वर्तते। अत्र एतद् विषये अयं विचारः तत्र सिद्धान्तकौमुदीव्यापि तथैव समागतः वर्तते यत् निष्कादिगण पठितेभ्यः शब्देभ्यः असमासे एव ठक् प्रत्ययः भवति, अन्यत्र न भवति। यथा निष्क इति शब्दः निष्कादिगणे पठितः, अत्र निष्कम् अर्हति नैष्कीकम् एवं रूपेण अत्र निष्कशब्दस्य एव समासः भवति, परमनिष्क इति शब्दात् समासः न भवति। एवमेव एतस्य मुख्यं तात्पर्यं, तद्विषये एव अत्र भाष्यकारः असमासे इति किमर्थम् इति कथितवान्। परन्तु तत्र प्रश्नः उदेति चेत् असमास इति ग्रहणं क्रियते तर्हि परं निष्केण क्रीतं परं नैष्किकम् इति रूपं यन्निष्पद्यते तत् एतस्य सिद्धिः कथं जायेत। अत्र ठञ् प्रत्ययः भवति, उत्तरपदस्य आदिवद्र भवति, पूर्वपदस्य न भवति, तत् परं नैष्किकम् इति रूपं जायते। भाष्यकारः कथयति नैतदस्ति, अयं प्रयोगः तथा न भवितुम् अर्हति यतोहि अत्र निष्कशब्दात् एव प्रत्ययः विधीयते। तत्र कः प्रसङ्गः यत् परं निष्काशब्दात् स्यात्? अत्र एवं भूतः प्रसङ्गः कः यत् परं निष्काशब्दात् भवति, निष्काशब्दात् प्रत्ययः विधीयते? यतोहि असमासे निष्कादिभ्यः इति सूत्रस्य तदेव तात्पर्यं भवति। तर्हि कथम् अत्र परं निष्कशब्दात् अत्र प्रत्ययः स्यात् इति एतद्विषये अत्र विचारः भवति। उच्यते नैव प्राप्नोति, अर्थात् परं निष्कशब्दात् प्रत्ययः न भवितुम् अर्हति अनेन सूत्रेण। अतः यदा तत्र परं निष्कशब्दात् अत्र प्राप्तः एव नास्ति तर्हि अत्र प्रतिषेधाय असमासीति ग्रहणस्य का आवश्यकता वर्तते? प्राप्तौ सत्यां निषेधः, यदा प्राप्तिरेव नास्ति तर्हि कथं निषेधः अत्र समागतः? इत्यर्थम् अत्र असमासीति ग्रहणस्य प्रत्याख्यानं पूर्वदृष्ट्या क्रियते केनचित् प्रतिपक्षिणा। अत्र भाष्यकारः कथयति एवं नास्ति,
तदंत विधिना प्राप्नोति यत्र तदंत विधिस्य प्रश्नः भवति कथं तदंत विधि भवितुम् अर्हेत। तत्र भाष्यकारः कथयति ग्रहणवता प्रातिपदिकेन तदंत विधि न भवितुम् अर्हति। कथमिति यतो हि अत्र ग्रहणवता प्रातिपदिक तदंत विधिर नास्ति इति अयम् नियमः वर्तते। तो तेन नियमेन निषेधात्र तदंत विधि स्यादेव नहि। अतः निषेध शब्दात् एव प्रत्ययः भवति न परम निष्कार शब्दात्। अतः अत्र असमास इति ग्रहणं व्यर्थम् इति कश्चन वदति। अत्र परम नैषिकम् इति विषयेपि अत्र कैयटः कथयति। अत्र ठञ् एव अत्र भवति, ठञ् प्रत्ययः वर्तते। निष्कशब्दस्य परिणामवाचित्वात् पूर्वेण प्राप्तः अनेन ठग् विधीयते एवं तत्र कथयति। एतद् विषये अत्र नागेशभट्टः परिणामवाचित्वात् इति प्रतीकमादाय वदति। पूर्वसूत्रे उन्मानस्य परिमाण ग्रहणेन ग्रहणात् इति भावः, पणपादादयोपि उन्मान एव इति बोध्यम्, परिणामान्तस्य असंज्ञाषाणयोः इत्युत्तर प्रतिवृद्धिः अत्र भवति। षाणिपर्युदासा च तत्रोन्मानमपि गृह्यते, परिणामविशेषा एव निष्कादयः वर्तन्ते। यद्यपि उत्तरपदस्य इति सूत्रभाषे अत्र संख्यायाः इति अनुवृत्तिः कथिता वर्तते, तथापि अत्रत्य प्रयोगरूपभाष्यविरोधेन उत्तरपदाधिकारप्रयोजनखण्डकपूर्वपक्षुक्तिः रूप एतद्भाष्यं प्रौढिबाधा इति अनेन प्रतिपादितं नागेशभट्टेन। अतः परिमाणान्तस्य इत्यन्तग्रहणमत्र चरितार्थम्। संख्यायाः इत्यनुवृत्तौ तु तद्वैयर्थम् स्पष्टमेव, यद्वा संख्यायाः इत्यनुवृत्त तत्र वाक्यभेदेन व्याख्येयं, तेन परिमाणान्तस्य इत्यस्य असंख्या पूर्वपदे क्वचित् कत्वं वर्तते, अर्थात् क्वचित् संख्या पूर्वपदत्वादपि कार्यं भवति। अत एव अस्यापि उत्तरपदे प्रवृत्तिः न तु न तत्राधिकारप्रयोजनम् इत्तदाशया। एतेन संख्यायाः संवत्सरसंख्यस्य च इत्यत्र संवत्सरग्रहणम् अन्यत्र परिमाणग्रहणे कालग्रहणज्ञापकम् इति भाष्ये उक्तं। तत्प्रामाण्याञ्च परिमाणान्तस्य संख्यायाः इत्यनुवृत्तिः अवश्यवाच्या, अन्यथा संवत्सरचेत् संख्यायाः इति नियमार्थता सम्भवेन उक्तार्थज्ञापकता न स्यात् इति कस्यचित् कथनं वर्तते, तत् व्यर्थं जातम्। परिमाणं तु सर्वतः इति लक्षणलक्षितपरिमाणस्य परिमाणत्वस्य संख्यायामेव काले अभावात् लक्षानुरोधेन असञ्जातविरोधन्यायेन न विधित्वम् अङ्गीकृत्य तद्ज्ञापनेन युक्तम् इत्यभिप्रायाश्चेत्याहु। पते विभाषाकारशापण इति सूत्रे अध्यर्थसौवर्णिकम् इत्यादिषु अनेन वृद्धिर्लक्ष्यते कैयटेन। अन्यथा समासकन् विध्योरेव तस्य संख्यात्वेन तदसमिति स्पष्टैव। एवमेव अत्र निष्कशब्दः परिमाणवाचि इति कृत्वा पूर्वसूत्रेण अत्र प्राप्तिः भवति ठञ् प्रत्ययस्य, यतोहि अत्र सर्वत्र प्राग्वते ठञ् इति सूत्रस्य अत्र अधिकारः वर्तते, यथा पूर्वमेव एतद्विषये विचारः सञ्जातः आसीत्। एवम् अत्र एतद्विषये अत्र विचारः भवति। अत्र अग्रे एतद्विषये अत्र उच्यते, अत्र क्षम्यतां, तत्र परिमाणदगोपच संख्यापरिमाण ठग् इति सूत्रेण अत्र ठग् प्रत्ययः भवति। पूर्वम् अत्र ठञ् प्रत्ययः प्राप्तः आसीत् इति यथा कैयटेन अत्र प्रतिपादितमासीत्। अग्रे तावत् अत्र भाष्यकारः एतस्य उत्तरं वदति असमास इति ग्रहणस्य। यद्यपि असमास ग्रहणविषये पूर्वपक्षा तस्य असमास इत्यस्य खण्डनं कृतं, यतोहि तत्र केवलं निष्कशब्दादेव भवति, परं निष्कशब्दात् नहि भवितुम् अर्हति, तदन्तविधिः अपि न प्राप्तुम् अर्हति, यतोहि ग्रहणवता प्राप्तिः तदन्तविधिर्नास्ति इति प्रतिषेधस्य जागरूकत्वात्।
अत्र भाष्यकारः एतस्य उत्तरं वदति, अतः उत्तरं पठति इति भाष्यग्रन्थः। तत्र कथय निष्कादिषु असमास ग्रहणं ज्ञापकं पूर्वत्र तदन्तात् प्रतिषेधः। अत्र असमासे निष्कादिभ्य इति सूत्रे, यत् सूत्रे असमासे इत्युक्तं वर्तते, तेन अत्र असमास ग्रहणं ज्ञापकं भवति। पूर्य किं ज्ञापकं भवति, यत् किं ज्ञाप्यम् एतद् ज्ञाप्ति आचार्य, पूर्वत्र तदन्त विधेः प्रतिषेधः न भवति। पूर्वत्र तदन्त विधेः प्रतिषेधः न भवति निष्कादिषु असमास ग्रहण ज्ञापकं पूर्वत्र तदन्तात् प्रतिषेधः। निष्कादिषु असमास ग्रहणं क्रियते ज्ञापनार्थं क्रियते। किं ज्ञाप्यं वर्तते एतद् ज्ञापति आचार्यः, पूर्वत्र तदन्त विधेः प्रतिषेधो न भवति। अत्र प्रश्नः भवति, पूर्वत्र तदन्त विधेः प्रतिषेधो न भवति यदा एवं ज्ञाप्यते, तदा एतस्य ज्ञापनस्य प्रयोजनं किं वर्तते, किमेतस्य ज्ञापने प्रयोजनम्। भाष्यकारः कथयति प्राग् वतेष्ठ इत्यत्र तदन्त विधि सिद्धा भवति। प्रागवतेष्ठ इत्यधिकारे ज्ञानी सूत्राणि कार्यं कुर्वन्ति, तत्र तदन्त विधि भवति, एतदेव एतस्य प्रयोजनं वर्तते। पुनः अत्र यः शंका कर्ता वर्तते सः कथयति नैतत् अस्ति प्रयोजनं, एतत् प्रयोजनं तु न भवति। कथमिति चेत् ग्रहणवता ग्रहणवता प्रातिपदिके तदन्त विधि प्रतिषिध्यते, न च ठञ् विधौ काचित् प्रकृतिः गृह्यते। प्रागवतेष्ठ इति सूत्रे कस्याश्चित् प्रकृतेः उल्लेखः नास्ति। यदा उल्लेखः नास्ति तत्र अत्र प्रगृहवता प्रातिपदिक तदन्त विधि अत्र प्रसिद्धते न वा ठग् विधौ काचित् प्रकृतिः गृह्यते। यदा प्रकृतिर्नास्ति ग्रहणवत प्रातिपदिक प्रकृतित्वेन अत्र प्रतिपदिकं गृह्यते, फलतः अत्र ग्रहणवता प्रातिपदिकम् अस्त्येव नहि, अतः तदन्त विधेः निषेधः कथं भवति महोदय। इदं तर्हि प्रयोजनम् अरहाद गोपुच्छ संख्या परिमाणाठक परम गोपुच्छेन क्रीतम पारम गोपुच्छिकम इति अत्र वर्तते। अत्र परम गोपुच्छ इति सूत्र, अत्र गोपुच्छ इति शब्दः वर्तते, तो गोपुच्छ तत्र अरहात अत्र गोपुच्छ संख्या परिमाण भिन्नात् अत्र अरहार्थे अत्र ठक् प्रत्यय भवति। अत्र परम गोपुच्छेन क्रीतं पारम गोपुच्छिक पुच्छकम् पुच्छिकम् इत्यत्र अत्र तदन्त विधि स्यात्, तेन प्रागवतेष्ठ इति सूत्रेण अत्र ठञ् प्रत्ययः भवितुम् अर्हति। अतः अत्र न स्यात् एतदर्थम् अत्र असमासे ग्रहणम् इति कृतं वर्तते। अत्र एतस्य विचार कर्तुः कथयति, विचारकर्ता कथयति एतदपि नास्ति प्रयोजनम्। एतत् यत् पारं गोपुच्छिकम् इति यद् वर्तते तत्र तदन्त विधि सिद्धा भवति इति विषये अत्र यत् प्रयोजनम् अत्र दत्तं वर्तते, तदपि एतद् विषये प्रयोजनं न भवितुम् अर्हति, एतदपि नास्ति प्रयोजनम्। विधौ प्रतिषेधश्च अयम्, अर्थात् विधौ प्रतिषेधः भवति, विधि विषय विधौ नाम विधि विषये प्रतिषेधः भवति। प्रतिषेधश्च अयं तु प्रतिषेधः, तत्र एतद् विषये अत्र विधौ प्रतिषेधः अथ च प्रतिषेधश्चायम् इति भाष्यग्रन्थः वर्तते, एतस्य तात्पर्यं किं वर्तते। एतद्विषये अत्र कैयटः प्रतिपादयति, सः कथयति विधौ प्रतिषेधः इत्यस्य यत्रो हि तत्र सूत्रद्वयं वर्तते, पूर्वादिनिः सपूर्वाच्च, पूर्वशब्दात् इनिः प्रत्ययः भवति, एवमेव सपूर्वात् शब्दात् तत्र इनिः प्रत्ययः भवति, यत् किं कृत पूर्वी इत्यत्र भवति। तो प्रत्ययविधौ ग्रहणवता प्रातिपदिकेन तदन्त विधिर्नासि, अत्र पूर्वादिनिः सपूर्वाच् इति प्रत्ययविधौ ग्रहणवता इति तस्याः परिभाषायाः ज्ञापिकत्वात् यत्रैव प्रत्ययः विधीयते
तत्रैव अनया तदंत विधि प्रतिषिध्यते। यथा अत्र गोपुच्छ संख्या परिमाणात् इत्यत्रापि गोपुच्छ संख्या परिमाण इत्यादयः शब्दः सर्वे भी तत् ग्रहणवत् प्रातिपदिकत्वेन अत्र गृह्यन्ते। तो अत्रापि अनेनापि ठक् प्रत्ययस्य प्रतिषेधः स्यात्। अतः अगोपुच्छ परिमाणादित्यनेन तु ठक् प्रतिषिध्यते इति न तदंत विधि प्रतिषेध नापि व्यवदेशत भाव प्रतिषेध भवति। अन्य एतद् विषय विचारयन्ति अन्ये त्वहु गोपुच्छात् परः ठक् साधुर् न भवति प्रतिषेधे विज्ञायमाने गोपुच्छ श्रुतेः सर्वत्र अविशेषात् केवलात् तदंतात् ठकः असाधुत्वं सिद्ध्यति। अर्थात् गोपुच्छ इति संपूर्ण शब्द एव गृह्यते, केवलं गोशब्दः केवलं पुच्छशब्दः अत्र न गृह्यते। गोपुच्छ श्रुतेः सर्वत्र अविशेषात् केवलात् तदन्ताच्च ठकः असाधुत्वं, केवलाच्च पुच्छशब्दात् केवलात् तदन्तात् ठकः असाधुत्वं सिद्ध्यति। न अत्र तदंत विधिना प्रयोजन अर्थात तद विधे अत्र प्रयोजन न अस्ति, तदभावे तत्प्रतिषेधस्य अप्रसंगः इति ज्ञापनस्यापि न प्रयोजनम् इति एवं रूपेण अत्र कैयटः एतस्य विषये स्वकीयं स्वरूपं कथयति। अतएव अत्र भाष्ये विधौ प्रतिषेध प्रतिषेधश्चायम् एवं तर्हि ज्ञाप्यति आचार्यः इतः उत्तरं तन्त विधे तदंत विधेः प्रतिषेधः न भवति। इतः उत्तरणम् असमासे निष्कातिभ्यः इतः उत्तरम् अत्र इतः उत्तरं तदंत विधे प्रतिषेधः न भवति। अत्रापि प्रश्नः भवति कथं तत्र अत्र किमेतस्य ज्ञापने प्रयोजनं, यद् ज्ञापनं क्रियते भवता यतः इतः उत्तरं तदंत विधे प्रतिषेधो न भवति तर्हि एतस्य ज्ञापनस्य प्रयोजनं किं वर्तते, किमेतस्य ज्ञापने प्रयोजनम्। अत्र भाष्यकारः समाददाति परायण तुरायण चन्द्रायणं वर्तयति इति सूत्रं वर्तते। तत्सूत्रम् द्विपरायण त्रिपरायण चांद्राणि इति शब्देभ्यः अत्र प्रत्ययं विदधाति इति एतस्य सूत्रस्य स्वरूपं वर्तते। यतो हि एतत् सूत्रं कथयति यत् एतस्य सूत्रस्य तात्पर्यं वर्तते परायण तुरायण चान्द्रायण शब्दात् अत्र ठञ् प्रत्ययः भवति। पारायणं वर्तयति पारायणिकः, तुरायणं वर्तयति तौरायणिकः, चान्द्रायणं वर्तयति चान्द्रायणिकः, एवम् एते प्रयोगाः तत्र विद्यन्ते। तत्र द्वयोः पारणयोः पारायणयोः समाहारः द्वि परायणम् एवम् अत्रैव तत्र त्रयाणां परायणानां समाहारः त्रिपरायणम् एवम् एतौ शब्दौ भवतः द्विगुसमासे तत्र द्विपरायणम् अर्हयति अर्हति एवं त्रिपारायणम् अर्हति इति विग्रहे अत्र ठञ् प्रत्यये कृते सति द्वैपारायणिकः त्रैपारायणिकः इति प्रयोगौ भवतः। तो अत्र तदन्त विधिः सिद्धा भवति। अत्रापि पारायण तुरायण चान्द्रायण अत्र ग्रहणवतः प्रातिपदिकत्वम् अत्र वर्तते, अतः अत्र न भवेत् एतदर्थम् अत्र असमासित ग्रहणं कृतं वर्तते इति वक्तुं शक्यते। भाष्यकारः कथयति एतदपि प्रयोजनं नास्ति, एतदपि प्रयोजनम् एतदपि नास्ति प्रयोजनं, वक्षत्येत प्राग्वते संख्यापूर्वपदानां तदन्तग्रहणम् अलुक्। अर्थात् प्राग्वते ष्ठञ् इति इत्यत्र इति प्राग्वतेः संख्यापूर्वतानां संख्यापूर्वपदाः पदानि यानि सन्ति तत्र तदन्तग्रहणं भवति एवम् अलुक् इत्यपि भवति। एवं रूपेण अत्र
विचारः संजातः वर्तते। यदा अत्र पूर्वत्रैव हि एत पूर्वत्रैव तर्हि प्रयोजनं खलयव माशतिल वृषक ब्रह्मणश्च अत्रापि एते शब्दाः अत्र गृहीतावन्ते। कृष्णतिलेभ्यः हितः कृष्णतिल्यः राजमाशेभ्यः हितं राजमाशम् अत्र यत् प्रत्ययः भवति। अत्र हितार्थे अत्र प्रत्ययः वर्तते, अतः अत्र प्रत्ययार्थं तत्र अत्र अनेन सूत्रेण असमासे निष्कादिभिः सूत्रेण न स्यात् तदर्थम् अत्र असमास इति ग्रहणम् अत्र कृतं वर्तते। एवम् असमासग्रहणस्य विषये अत्र प्रयोजनं भगवता भाष्यकारेण प्रतिपादितम्। एतद्विषये तत्र राजमाश्यम् इति पदमादाय कैयटस्य अपि किञ्चित् कथनं वर्तते। राजमाश्यं तु राजमाश राजमाशेभ्यः इतं राजमाश्यम् इति विषये ननु राजमाशब्दस्य जात्यन्तरवाचित्वात् मा शब्दस्य अनर्थक्यात् अत्र प्रत्ययः न प्राप्नोति। इति राजमाश इत्यत्र राजमाशः राजमाश शब्दः अत्र भिन्न जाति विशेषस्य वाचकः तद्घटकः यः माषशब्दः सः अनर्थकः वर्तते। अतः केवलं माषशब्दात् प्राप्तिरेव तत्र प्रत्ययस्य प्राप्तिरेव न भवति, अतः कथम् अत्र दोषः अत्र दत्तः वर्तते। भाष्यकारेण कैयटेन एतत् समाधानम् उक्तं नैष दोषः यथा एकविंशतिः नारसिंहः एकविंशतिः नरसिंहः गौरखरः लोहितशालिः इत्यादीनां समुदायानाम् अर्थान्तराभिधायित्वेऽपि न अवयवानाम् अनर्थक्यं भवति तथा अत्यापि अत्रापि राजमाशघटकः तत्र राजमाश माश इति शब्दः अपि अनर्थकः न भवति। राजमाश शब्दस्य वस्तुन् तत्र भिन्नविषयवाचकत्वेपि मा शब्दस्वतन्त्रतया तत् वाचकत्वं वर्तते एव। शब्दसंस्कारा हि शास्त्रे सर्वत्र परिकल्पितम् अर्थम् अर्थवत्ता एव तत्र आधीयते। तात्विकी तु वाक्यस्यैव वर्तते, अतः तस्यैव अर्थस्य प्रत्यायनात् अत्र प्रयोगः भवति। एवं रूपेण कैयटेन अत्र प्रतिपादितम्। अग्रे तावत् वार्तिककारः एतस्मिन् विषये वदति यत् प्राग्वते संख्यापूर्वपदानां तदन्तग्रहणम् अलुकि प्राग्वते ष्ठञ् इति सूत्रं वर्तते। तो प्राग्वतेः अर्थात् प्राग्वते ष्ठञ् इति इत्यत्र तेन तुल्यं क्रिया चेत् वतिः इति वति शब्दात् अत्र वतिः इति गृह्यते। ततः पूर्वं संख्यापूर्वपदानि यानि प्रातिपदिकानि सन्ति तत्र तदन्तग्रहणम् अलुकि कर्तव्यम्, अर्थात् तत्र तदन्तग्रहणमपि भवति एवं तत्र लुगादिकार्यमपि तत्र अलुक इत्यापि कर्तव्यम्। यथा अत्र परायण तुरायण चन्द्रायणं वर्तयति इति सूत्रे परायण तुरायण इति शब्द शब्दौ वर्तेते चन्द्राणि इति शब्दः अथ इति सर्वेपि शब्दाः सन्ति। तत्र यथा पूर्वम् उक्तं द्वयोः पारायणयोः समाहारः द्विपारायणं त्रयाणां पारायणानां समाहारः त्रिपारायणं द्विपारायणं वर्तयति द्वैपारायणिकः त्रिपारायणं वर्तयति त्रैपारायणिकः अत्र कार्यं भवति इति अत्र तदन्तग्रहणस्य अत्र फलं वर्तते। एवम् अलुक् विषये फलमस्ति। अलुक् इति किमर्थम् इति प्रश्नः भवति। अलुक् विषये अत्र स्वरूपं दर्शितं यथा द्वाभ्यां शूर्पाभ्यां क्रीतम् इति विग्रहे अत्र तेन कृतम् इति सूत्रेण अत्र प्रत्ययः भवति। तेन अत्र द्वाभ्यां तत्र द्वाभ्यां द्विशूर्पम् अत्र लुकि कृते सति द्विशूर्पं त्रिशूर्पम् अत्र अध्यर्थ इत्यादि सूत्रेण ठञ् प्रत्ययस्य लुक् भवति। अत्र शूर्पादयनतरसां सूत्रेण
अत्र कदाचित मतलब तत्र ठय प्रत्यय भवति, कदाचित अय प्रत्यय भवति, अत्र सुपादनेति सूत्रेण अय प्रत्यय भवति, पक्षे अत्र ठय प्रत्यय भवति, तेन अत्र द्वै शूर्पम् त्रैशूर्पम् द्विशूर्पम् त्रिशूर्पम् इति रूपद्वयं सिद्ध्यते। एवम् अत्र यदा ठय प्रत्यय भवति तदा द्वि शौर्षिकम् द्विशौर्पिकम् त्रिशौर्पिकम् उत्तरपदस्य वृद्धिः अत्र भवति। एवं रूपेण अत्र एतौ प्रयोगौ अत्र दर्शितौ वर्तेते। अत्र अलुक् भवति अर्थात् अत्र लुक् न भवति। यदा लुक् स्यात् तर्हि द्विशौर्पिकम् त्रिशौर्पिकम् इति रूपस्य स्थितिः कथं स्यात्? अत्र परिणामान्तस्य इति सूत्रेण उत्तरपदिवृद्धिः भवति, तेन द्विशौर्पिकम् त्रिशौर्पिकम् इति रूपद्वयम् इति रूपे भवतः। अतः अनेन इत्थम् आयातम् यत् प्राग्वतेः संख्यापूर्वपदानां तदन्तग्रहणम् भवति। यदा तेन द्विनिष्क इति शब्दात् त्रिनिष्क इति शब्दात् तत्र कार्यं न स्यात्, प्रत्ययः न भवेत्। एतदर्थम् अत्र असमासग्रहणं चरितार्थं वर्तते। फलतः अत्र असमासग्रहणं यत् वर्तते तत् अत्र प्रत्याख्यातं न भवति, अपि तस्य समासविषये प्रत्ययः न भवेत्। एतदर्थम् अत्र असमासग्रहणं चरितार्थं भवति। एवं विचारः अत्र सूत्रे समायातः। अग्रे सूत्रं वर्तते शताच्च ठन्यता वशते। शताच्च ठन्यता वशते इति सूत्रविषये अत्र काशिकाकारः कथयति यत् अर्हादगोपुच्छात् सूत्रेण अर्हात् इत्यस्य अनुवृत्तिर्भवति। तेन शतशब्दात् ठन् प्रत्ययः यत् प्रत्ययः एतो प्रत्ययो भवतः। कदा? तत्र यथा शत अभिधानं तत्र न भवेत्, अतैव लिखा अशते। अशतरथा अशते अभिधेय, अर्थात शत भिन्ने अभिधेय वर्तते। अर्हिये स्वर्थेषु अर्हि अर्थे भवति। अतैव अत्र कनोपवादः, एतत् सूत्रं कनः अपवादः भवति। तेन शतेन कृतं सत्यम्। अत्र अभिधानं यत् वर्तते तत्क्रीत वस्तुना भवति, शत संख्या अभिधानं भवति। अत्रैव अशते अभिधेय, शत भिन्ने अभिधेय एव भवति। सत्यं विद अशते इति किं? शतं परिमाणम् अस्य इति शतकम्। अत्र शत शब्दः अत्र परिणाम परिमाणे विशेषस्य वाचकः भवति इति कृत्वा अत्र अत्र ठन् प्रत्ययः यत् प्रत्ययः न भवति, अपि तु शतं परिमाणम् अस्य अति अत्र कन् प्रत्ययः भवति, तेन शतकं निदानं जायते। प्रत्ययार्थः अत्र सङ्घः, सङ्घानां समुदायः अत्र वर्तते। शतमेव वस्तुतः प्रकृत्यर्थात् न भिद्यते। शतशब्दः अत्र प्रकृत्यर्थात् न भिद्यते। इह तु न भवति शतेन कृतं सत्यं शाटकशतकम् अत्र न भवति। शतिकं शाटकशतम् अत्र इह तु न भवति शतेन कृतं सत्यं शाटकशतं शतिकं शाटकशतम् अत्र न। वाक्येन यत्र प्रत्ययार्थस्य तत्त्वं गम्यते न श्रुत्या, तो शतेन कृतम् इत्येव भवति, तेनैव शाटकशतं शाटक शतिकं शाटक अनेन ज्ञायते, अत्र न भवति। तथा उक्तं शतप्रतिषेधे न्यशतत्वे अप्रतिषेधः अन्यशतत्वे, शतप्रतिषेधे अन्यशतत्वे अप्रतिषेधः, अन्यशतत्वविषये प्रतिषेधः न भवति इत्यर्थः इति आह। अत्र सूत्रे शताच्चोठन्यता वशते इति चकारग्रहणं किमर्थं वर्तते? चकारः अत्र असमास इत्यनुकर्षणार्थः, अर्थात् असमासः इत्यस्य अत्रापि सम्बन्धः भवति। तेन द्वौ च शतं च द्विशतं, द्विशतेन कृतं द्विशतकम् इत्यत्र त्रिशतकम् इत्यत्र न भवति प्रत्ययः। प्राग्वते संख्यापूर्वपदानां तदन्तग्रहणम् अलुकि,
तो प्रागवते संख्या पूर्व पदानां तदंत ग्रहण भवति अलुकित्यस्यापि ग्रहण भवति इत्यनया इष्टया समासाद् प्राप्नोति अर्थात अनया रीते यदि इष्ट समासे प्राग वर्तते तत्रा प्राप्नु एदम सदाचठन्यता वसते इति सूत्र विषये कैयटेन अत्र प्रतिपाद क्षमतां काशिकाकारेण अत्र प्रतिपादितम् भाष्य ग्रंथस्य विचारात् पूर्वम् अत्र कैयटः सदाचठन्यता वसते इति सूत्र विषये किमपि पूर्वं विचारं प्रस्तुतवान् अत्र संख्या अतिशदन्तायः कन् इति सूत्रात् अत्र कनि प्राप्ते तत्प्रवाद्य ठन प्रत्ययस्य यत् प्रत्ययस्य विधानम् एतत् सूत्रं करोति तत्र अशते इति प्रत्यार्थ विशेषणं वर्तते न प्रकृतेः असंभवात् नहि शत शब्द से अशते वृत्ति अतः अत्र प्रत्यार्थ विशेषण वर्तते प्रकृति विशेषण नास्ति अर्थात अशते प्रत्ययार्थे एतम् तात्पर्य भवति नहि शत शब्द से अशते वृत्ति संभव तत्र प्रत्यार्थस्य द्विविधं शतत्वं वर्तते तदम प्रकृत्यर्थ व्यतिरिक्त संख्येय संख्येयांतर विषयम् यत्र प्रकृत्यर्थ व्यतिरिक्त संख्येय स्वरूपम् यद् भवति अथवा प्रकृत्यर्थ विषयम् एवं द्वितीय विषय द्वयम् तस्य भवति द्विविधं प्रत्यर्थस्य द्विविधं शतत्वत्र गृह्यते प्रकृत्यर्थ व्यतिरिक्त संख्येयांतर विषयकम् प्रकृत्यर्थ विषयकम् तत्र पूर्वं यथा शतेन कृतं सत्यं षाटकशतम् अपरं तु शतम् अध्यायः परिमाणम् अस्य ग्रंथस्य शतक इति तो अत्र केवलं प्रत्योत्पादनाय प्रकृति प्रत्यार्थयोर् भेद विवक्षा तात्विकः तात्विकस्तु अभेदः इति प्रत्यार्थस्य एकत्वे शतत्वम् अस्त्येव यथा शतम् इति एकत्वे विभक्तिवाच्ये सत्यपि शतत्वं न निवर्तते अर्थात् शतत्वं तत्र तिष्ठत्येव एवं कश्चन विचारः कैयटेन अत्र पूर्वं विहितः भाष्य व्याख्यानपूर्वं सूत्रे एव अयं विचारः समाख्यः अत्र कैयटः एतस्य विचारं यदा उक्तवान् अनन्तरमेव अत्र वार्तिककारः वार्तिकं प्रस्तौति शत प्रतिषेधे अन्य शतत्वे अप्रतिषेधः यदा शत इत्यस्य प्रतिषेधः भवति तदा अन्य शतत्वं यत्र कुत्रापि वर्तते तस्य प्रतिषेधः अत्र न भवति इति वक्तव्यम् तेन किमायाति इह महाभूत शतेन कृतं सत्यं षाटकशतम् अत्र न भवति अन्य शतत्वम् इति किं शतकं निदानं अत्र भिन्नार्थे अत्र शतक इति शब्दः वर्तते निदानार्थे तस्य अग्रहणम् अत्र तु न भवति एवम् अत्र विचारः अत्र शतक प्रतिषेध विषये सञ्जातः अत्र पुनः विचारः भवति कैयटः कथयति शत प्रतिषेधः इति शत प्रतिषेधे इति अत्र भाष्यग्रन्थमादाय तत्र अद्य अर्थस्य निषेधः माभूत् शत प्रतिषेध तत्र केचिदाहु न्यायसिद्धः एव अर्थः वार्तिककारेण प्रतिपादितः प्रकृत्यर्थस्य शतस्य यत्र प्रत्ययार्थत्वं तत्र अन्तरङ्गम् अहेयम् अर्थात् अन्तरङ्गं तत्र गृहीतव्यम् इत्यर्थः संख्यान्तरा साधारणं च सतत्वम् अन्यत्र तु सत्यं षाटकशतम् इत्यादौ शब्दान्तर प्रयोग समधिगम्यत्वात् बहिरङ्गम् इति तत्र प्रतिषेधस्य अप्रसङ्गर्थात् तत्र प्रतिषेधः न भवति अत्र केचन आचार्याः एतद्विषये भिन्नतया विचारयन्ति सः विषयः अन्यत्याः इत्यनेन कैयटेन प्रतिपादितः कैयटः कथयति शतकः ग्रन्थः इत्यत्र ग्रन्थस्य एकत्वसङ्ख्यत्वात् शतत्वम् अनुमीयते तत्र यथा वृक्षः
इत्यत्र मूलाद्यवय संवेत बहुत्व संख्याश्रयम बहुवचनम न भवति एवं अशते इति प्रतिषेधः न ग्रंथे न प्राप्नोति संख्या विषय प्राप्नोति ग्रंथ विषय न प्राप्नोति अतएव तथा अन्य शतत्व प्रतिषेधा भावात् सामर्थ्यात् अनुमीयते शतत्व विषयः तो शतत्व विषय प्रतिषेधा तो संबंधित एवं चत शतम गावः परिमाणम अस्य गो संघस्य शतकः गो संघः इत्यत्र प्रतिषेधः भवति यतो हि तत्र शत शब्द से तथा भूतस्य प्राधान्यत्वात् आपिशलकाशकृत्स्नयोस्त्वग्रन्थे इति वचनात् अन्यत्र प्रतिषेधः न भवति अन्यत्र प्रतिषेधः भवति इति कथयति नियतकालाश्च स्मृतयः व्यवस्था हेतवः इति मुनित्रय मतेन आद्यत्वे साध्वसाधु प्रविभागः अर्थात नियत कालाश्च स्मृतयः व्यवस्था हेतवः नियत काला तत्र यावान् कालः तेषां तासां स्मृतीनां कृते वर्तते तस्मिन्नेव काले ताः तत्र उचितानुचित निर्णयदाने समर्थाः भवन्ति इति तस्य तात्पर्यम् अतएव अत्रोच्यते नियत कालः स्मृतयः भवन्ति तत्र नियत कालस्य कालानां स्मृतीनां विषये तत्र तस्मिन्नेव काले कार्यं भवति अन्यस्मिन् काले कार्यं न भवति अतएव अत्र अयं विचारः पय्यटेनापि विहितः अतः अत्र मुनित्रय मतेन अद्यत्वे साध्वसाधु प्रविवेकः करणीयः मुनित्रय मतत्व तात्पर्यं किं भवति भाष्यकारस्य यत् कथनं वर्तते तत्र मुनित्रय सम्मतिः तत्र आयाति सम्यक्तया इति कृत्वा भाष्ये तादृशः विचारः वर्तते स विचारः अवश्यमेव करणीयः इति कथनस्य आशयः अत्र अग्रे अत्र एतद् विषये अहेयम् इति प्रतीकमादाय अहेयम् इति स्वरूपं कैयट ग्रंथे आयातम् तत्र कैयटेन अत्र कथितः वर्तते अयं शब्दः यत् अत्र अहे इति विषये कथितं वर्तते प्रकृत्यर्थशतस्य यत्र प्रत्ययार्थत्वं तत्र अन्तरङ्गम् अहे अहेयम् अत्याज्यमित्यर्थः अहेयम् इत्यस्य इति शब्दः अत्र हेतुविषये वर्तते अन्यशतत्वे प्रकृत्यर्थातिरिक्तगतशतत्वस्य प्रत्ययार्थः अर्थात प्रत्यर्थात प्रकृत्यर्थारिक्त गत यत्र शतत्वं प्राप्यते तद् विषये उक्तम वर्तते तत्र अंतरंगम अर्थात पदांतर समिव्याहारान अपेक्षत्वात् अंतरंगत्वं वर्तते एवं सत्यम शाटक शतम इत्यादि सत्यम शाकट द्वयम् इति विचारः भवति तादृश प्रयोग अपयाति एवं अयं भूतः अत्र विचारः एतस्य सूत्रस्य विषये सञ्जातः अग्रे तावत् सूत्रं वर्तते संख्यायाः अतिशदन्तायाः कम् इति सूत्रं वर्तते एतस्य सूत्रस्य विषये अत्र वर्तते तावत् काशिकाग्रन्थः काशिकाकारः कथयति आर्हात इति सूत्रता आर्हाद गो संख्या इत्यादि सूत्रात पूर्वात एव आर्हाद गो कुछ इत्यादि सूत्रात अत्र आर्हात इत्यस्य अनुवृत्तिर वर्तते न संख्यायाः अत्यन्तायाः अशदन्तायाः कन प्रत्ययः भवति आर्हियेषु अर्थेषु एतत् सूत्रमपि ठञ् प्रत्ययस्य बाधा भवति पञ्चभिः क्रीतः पञ्चकः पटः
अत्र पंच शब्दात् कन् प्रत्यय कृते सति पंचक्रिय शब्दाः निष्पद्यते एवं बहुभिः क्रीतः बहुकः गणेन क्रीतः गणकः एवं रूपेण सर्वेषाम् अत्र स्वरूपं सिद्ध्यते। अत्र प्रयोगः दत्तः वर्तते बहुकः बहुसंख्याम अर्हति बहुकः गणम अर्हति इति गणकः अतिशदन्तायाः इति किम् अर्थात् त्यंत शदन्ताया संख्या तस्याः ग्रहणं न भवति अत्र त्यंत संख्या वर्तते सप्तति एवमेव शदन्ता संख्या भवति चत्वारिंशत् इति संख्या तत्र कार्येण भवति अर्थात् तत्र कन् प्रत्ययः न भवति तो अत्र साप्ततिकः इत्यत्र एवं चत्वारिंशत्कः इत्यत्र किं भवति अत्र विचारणीयं वर्तते। अत्र एवमस्ति यत् अत्र सप्ततिकः चत्वारिंशतिकः अत्र ठक् ठै प्रत्ययः वर्तते न तु कन् प्रत्ययः तेन सप्तति भावः साप्ततिकः चत्वारिंशद् चत्वारिंशतिकः इति स्वरूपं वर्तते अर्थवतः ति शब्दस्य ग्रहणात् डुतेः ग्रहणात् डतेः परिदासः न भवति अर्थात् अर्थवत् त्यन्तस्यैव प्रतिषेधः भवति अतः डति प्रत्ययान्त यः कश्चन शब्दः वर्तते प्रतिषेधः तस्य निषेधः यथा कथिकः इति वर्तते तु कति शब्दात् अत्र कन् प्रत्यये सति कृते कथिकः इति रूपं निष्पद्यते एवम् एतत् सूत्रविषये काशिकाग्रन्थे विचारः वर्तते। अत्र सूत्रे भाष्यकारः किं विचारयति वदामस्ताम् डतेश्चेति वक्तव्यम् अर्थात् संख्या अतिशदन्तायाः कण् इत्यत्र डति इत्यस्यापि ग्रहणं करणीयम् इहापि यथा स्यात् कतिभिः क्रीतं कतिकं किं पुनः कारणं सिद्ध्यति त्यन्तायाः न इति प्रतिषेधः प्राप्तः अत्र त्यन्तायाः संख्या अत्र प्रतिषेधः प्रतिषेधः नास्ति। अग्रे तावत् अत्र उच्यते किं पुनः कारणं न सिद्ध्यति अत्र किं कारणं कतिकम् इति रूपं स्यात् कतिभिः कृतं कतिकम् इति उच्यते त्यन्तायः न इति प्रतिषेधः प्राप्तः अत्र त्यन्तायाः शदन्तायाः कन् संख्यावाचिनः शब्दात् अत्र कन् प्रत्ययः न भवति इत्यत्र प्रतिषेधः प्राप्नोति उच्यते ति प्रतिषेधात् डति ग्रहणम् इति तदर्थम् अत्र अर्थवत् ग्रहणाश्रितः ति प्रतिषेधात् डति ग्रहणम् इति चेत् अर्थग्रहणात् सिद्धम् अर्थग्रहणात् सिद्धम् एवम् अत्र भाष्यकारः अग्रे विचारयति ति प्रतिषेधात् डति ग्रहणम् इति चेत् अर्थवत् ग्रहणासिद्धम् अर्थात् ति शब्देन अत्र डति ग्रहणस्य आवश्यकता नास्ति अर्थवत् ग्रहणात् एव सिद्धम् यतो हि अर्थवतः ति इत्यस्य ग्रहणम् अर्थवतः शत् इत्यस्य ग्रहणं कति इत्यत्र यः ति शब्दः सः अर्थवान् नास्ति तस्मात् हेतोः तस्य ग्रहणं न कर्तुं शक्यते ति प्रतिषेधात् डति ग्रहणमिति चेत् अर्थवत् ग्रहणासिद्धम् अर्थवत् ग्रहणेनैव अत्र सिद्धं भवति तेन अत्र डवतु प्रत्ययान्तः डति प्रत्ययान्तः कति शब्दः वर्तते तत्र ति इति अनर्थकः वर्तते सम्पूर्णः अति इति अर्थवान् वर्तते प्रत्ययः अतः
अत्र ति प्रतिषेधात् डति ग्रहणम् इति चेत् अर्थवत् ग्रहणा सिद्धम् अर्थात् अर्थवत् ति इत्यस्य तत्र अभावात् तत्र तस्य निषेधः न भवितुमर्हति अर्थात् तत्र कार्यं भवति इत्युक्ते अग्रे तावत् उच्यते नैषा परिभाषा ये शक्या विज्ञातुम् अर्थवत् ग्रहणे अनर्थस्य ग्रहणम् इति परिभाषा तु अत्र प्रवर्तते एव न हि केवलेन प्रत्ययेन अर्थः गम्यते केवलेन प्रत्ययेन अर्थः एव न गम्यते तर्हि अर्थवता प्रातिपदिकेन तदन्तमिति नास्ति एवं क्षम्यतां तत्र अर्थवत् तत्र यत् एवम् उच्यते यत् अत्र विंशतिशब्दे यः अत्र षट् इति वर्तते सः अर्थवान् वर्तते वर्तते किन्तु तस्य निषेधसमये अत्र कार्यं भवति किमर्थं यतो हि अर्थ अत्र कति इत्यत्र ति यः वर्तते सः अर्थवान् नास्ति समाधेतो अत्र कति शब्दस्य ग्रहणं भवति तत्र कति का हि रूपं सिद्धं भवति अत्र भाष्यकारः यत् कथयत् नैषा परिभाषा शक्या विज्ञातुं नहि केवलेन प्रत्ययेन अर्थः गम्यते अर्थात् अर्थवद्ग्रहणे नानर्थस्करणे इति प्रत्येक विषये तु एषा परिभाषा न प्रवर्तते कथमिति चेत् केवलेन प्रत्ययेन हि कश्चन अर्थः गम्यते यदा कश्चन अर्थः गम्यते एव तर्हि अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा प्रवृत्तौ तत्र न कश्चन हेतुविशेषः सिद्ध्यते कथं गम्यते सप्रतीकेन तो सप्रतीकेन गम्यते अर्थात प्रकृत्या सह एव प्रत्ययः स्वम् अर्थम् कथयति का तर्हि एषा परिभाषा कर्तव्या भवति तो अत्र एवं भूता क्व तर्हि एषा परिभाषा क्व अर्थात् कुत्र एषा परिभाषा करणीया भवति उच्यते यानि एतानि शब्दसङ्घातग्रहणम् यानि एतानि शब्दसङ्घातग्रहणानि यत्र शब्द समुदाय से ग्रहण बहुत तत्र विषय उच्यते ऋतु तथा नास्ति यत्र ही कर्तव्यम वक्तव्यम उच्यते न वक्तव्यम अर्थ ग्रहण सिद्धम अत्र अर्थ ग्रहण अर्थ यदा अर्थ क्रियते तरह तत्र प्रयोजन न्यून भवति एवं रूपेण अत्र प्रतिपादित ननु चोक्तम नैषा परिभाषा शक्या विज्ञातुम न केवलेन प्रत्ययेन अर्थागम्यते केन तर्हि सप्रतीकेन उच्यते केवलापि प्रत्ययेन अर्थागम्यते केवलेन प्रत्ययेनापि कदाचित् अर्थं गम्यते कथं गम्यते उच्यते उक्तम अन्वयव्यतिरेकाभ्याम तद् गम्यते अर्थात अन्वयव्यतिरेकाभ्याम कार्यकारणभाव एतस्य कारणस्य सत्त्वे एतत् कार्यं मम भवितुम् अर्हति एवम् अत्र कैयटोपि तथैव विचारति केवलेनापि शास्त्रव्यवस्था हेतुः अन्वयव्यतिरेकगम्या अर्थवत्ता आश्रियते शास्त्रव्यवस्था विषये अन्वयव्यतिरेकाव्यवस्था कार्यकारणाभ्याम् प्रत्ययानापि अर्थवत्ता अंगीक्रियते अतएव शे ग्रहणम् ग्रहणात् काशे कुशे इत्यत्र शे शब्दस्य ग्रहणाभावः अत्र शे इत्यस्य विषये वर्तते यदा शे इति यद् वर्तते तत्र स्वरूपम् आयाति शे इति विषये कथयामस्तावत् शे इत्यस्य अत्र शे प्रत्यान्तः यः भवति तत्र प्रगृह्यसंज्ञा तस्य वशे शे इति प्रगृह्या स्यात् इति शे इति सूत्रे उक्तमस्ति तेन अस्मे इन्द्रा बृहस्पति अस्मे इत्यत्र भवति अत्रापि तथैव विचार्यते यदा शे इति गृह्यते तर्हि काशे कुशे इति घटकः यः शे शब्दः तस्यापि ग्रहणं स्यात् तत्राय प्रकृतिभावः प्रसज्येत इति धिया एतत् उक्तं वर्तते अतः अत्र एव उक्तं वर्तते अत्र त
तत्र कार्यं न स्यात् तत्रैव स्यात् एतदर्थम् एतत् कथनं चरितार्थं भवति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।